अभिषेकोत्सवान् तस्मात् यस्य निर्यातनोत्सवः अत्यरिच्यततां वन्दे भव्यां भरतदेवताम् उपास्य वर्षाणि चतुर्दशत्वाम् उत्तारिकामुत्तरकोशलस्थाः सनन्तनाद्यैरपि दुर्विगाहम् सान्तानिकम् लोकमवापुरग्र्यम् पादावनि प्रत्ययितो हनुमान् सीतामिव त्वाम् चिरविप्रयुक्ताम् प्रणम्य पौलस्त्य रिपोरुदन्तम् विज्ञापयामास विनीतवेषः तवाभिषेकान्मणिपादरक्षे मूले निषेकादिववृद्धियोग्यात् जहुस्तदैव त्रिदशाङ्गनानाम् प्रम्लानताम् पत्रलताङ्कुरादी सर्वतस्त्वदभिषेकवासरे सम्यगुद्धृतसमस्तकण्टके राघवस्य विपिनेषु पादुके यत्र कामगमता व्यवस्थिता किं चतुर्दशभिरेषवत्सरैः नित्यमेव मणिपादुके युवाम् पादयोस्त्रिभुवनाधिराजयोः यौवराज्यमधिगच्छत स्वयम् रामस्य राक्षसवधत्वरितस्य काले पादावनि प्रकटयन्निव पार्ष्णिगुप्तिम् आचित्रकूटमधिगम्य शशंसवार्ताम् अव्याहतत्वदभिषेकमृदङ्गनादः भद्राणि देवि जगताम् प्रतिपादयिष्यन् प्रागेव येन भवतीम् भरतोऽभ्यषिञ्चत् मन्ये कपीश्वरविभीषणयोर्यथावत् सन्तन्यते स्म तत एव किलाभिषेकः संविद्यमानस्तमसा सरयूपनीतैः संवर्धितस्तव शुभैरभिषेकतोयैः मन्ये बभूव जलधिर्मणिपादरक्षे रामास्त्रपावकशिकाभिरशोषणीयः पादावनि त्वदभिषेचन मङ्गलार्थम् भेरीशतम् भृशमताड्यत यत्प्रतीतैः आकर्ण्य तस्य तगसा तुमुलम् निनादम् लङ्गाकवाटनयनानि निमीलितानि तापोद्गमस्त्वभिषेकजलप्रवाहैः उत्सारितस्त्वरितमुत्तरकोसलेभ्यः लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोधसुदृशाम् हृदयेषु वासम् आवर्जितम् विधिवितामणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आसीन्निदानमभिषेकजलम् त्वदीयम् नक्तञ्चरप्रणयिनीनयनोदकानाम् देवि त्वया स्नपनसम्पदि संश्रितानाम् दग्धे पुरे दशमुखस्य बलीमुखेन आसीत्ततः प्रभृतिविश्वजनप्रतीतम् अभ्योऽग्निरित्यविततम् वचनम् मुनीनाम् आयोध्यकैस्त्वदभिषेकसमिद्धहर्षैः आध्मा पिता श्रुतिसुखम् ननु ते तदानीम् रामस्य राक्षसशिरोलवने व्यशाम्यन् येषाम् ध्वनिर्विजय शङ्खरवो बभूव प्रथयितुमभिषेकम् पादुके तावकीनम् दुरितशमनदक्षे दुन्दुभौ ताड्यमाने सपदि परिगृहीतम् साद्वसम् देवि नूनम् दशवदनवधूनाम् दक्षिणैर्नेत्रकोशैः रघुपतिपदरक्षे रत्नपीठे यदा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चन् वसिष्ठः दशमुखमगिषेभिर्देवि बाष्पायिताभिः स्तनयुगमभिषेक्तुम् तत्क्षणादन्वमंस्थाः रामास्त्राणि निमित्तमात्रमिहते लब्धाभिषेकाः स्वयम् रक्षस्तक्षपयाम् चकार भवति भद्रासनस्थायिनी
यद्दोष्णां मतिवेलदर्पतवधुज्वालोष्मलानां तदा निष्पिष्टैः कलधौतशैलशिखरैः कर्पूरचूर्णायितम्। श्रुत्वैवं हनुमन्मुखात् रघुपतेः प्रत्यागतिं तत्क्षणात् आसीदत् भरतानुवर्तनवशात् आरूढकुम्भस्थलाम्। कालोन्निद्रकदुष्णदानमदिरामाद्यद्भिरेफध्वनिः श्लाघाचाटुभिरस्तुतेव भवति शत्रुञ्जयः कुञ्जरः। प्रत्यागतस्य भवतीमवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीताम्। पूर्वाभिषेकविभवाभ्युचितां सपर्याम् मध्ये सताम् अकृतमैथिलराजकन्या। सम्प्रेक्षमैथिलसुता मणिपादरक्षे प्रत्युद्गतस्य भवतीं भरतस्य मौलौ। निर्दिश्य स निभृतमञ्जलिनः पुरस्तात् ताराधिका प्रियसखीरशिषत्प्रणन्तुम्। तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वम्। तेनैव खल्वभजतां मणिपादरक्षे रक्षःप्लवङ्गमपती भवतीं स्वमूर्ध्ना। निर्वृत्तराक्षसचमो मृगया विहारः रङ्गेश्वरः स खलु राघववंशगोप्ता। वंशक्रमादुपनतं पदमादधानः मान्यं पुनस्त्वयि पदं निदधे स्वकीयम्। तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः। प्राप्ताभिषेकविभवामपि पादुके त्वाम् आनन्दबाष्पसलिलैः पुनरभ्यषिञ्चन्। मातस्त्वयैव समये विषमेऽपि सम्यग् राजन्वतीं वसुमतीम् अवलोक्य रामः। सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतिश्रवयतैव चकारराज्यम्। पादावनिप्रतिगतस्य पुरीमयोध्याम् पौलस्त्यहन्तुरभिषेकजलार्द्रमूर्तेः। अंसे यथार्गमधिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव। यासौ चतुर्दशसमाः पतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या। विन्यस्यतां रघुपतेर्भुजशैलशृङ्गेः भूयोऽपि तेन सहितां भवती बभार। निस्तीर्णदुःखजलधेरणघस्य देवी त्वत्सम्प्रयुक्तरघुनाथपदान्वयेन सद्यः सनन्दनमुखैरपि दुर्निरीक्षा साम्राज्यसम्पदपरा भरतस्य जज्ञे। निर्गत्य देवि भरताञ्जलिपद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन। पद्मेव भद्रमखिलं मणिपादरक्षे प्रादुश्चकार भवती जगतां त्रयाणां। रघुपतिमधिरोऽप्यस्वोचिते रत्नपीठे प्रगुणमवजथास्त्वं पादुके पादपीठम्। तदपि बहुमतिस्ते तादृशी नित्यमासीत् क्वनु खलु महितानां कल्प्यते तारतम्यम्। अनुवृत्तरामभावः शङ्के निर्विष्टचक्रवर्ती पदाम् अधुनापि रङ्गनाथः स चमत्कारं पदेन भजति त्वाम्। इति श्रीपादुकासहस्रे निर्यातनापद्धतिरष्टमी।